नमो भगवते वासुदेवाय। एकादश स्कंद अथ तृतीयोऽध्यायः। राजा उवाच परस्य विष्णुरीशस्य मायिनामपि मोहिनीं मायां वेदितुमिच्छामो भगवन्तो ब्रुवन्तु नः। नानुतृप्येजुषन् युष्मद्वचो हरिकथामृतं संसारतां पनीतप्स्तो मर्त्यस्तापसभेखजम्। अंतरिक्ष उवाच एभिर्भूतानि भूतात्मा महाभूतैर्महाभुज ससर्जोच्च वचान्याद्यः स्वमात्रात्म प्रसीदै। एवं सृष्टानि भूतानि प्रविष्टः पंचधातुभिः एकदा तसधात्मानं विभजन् जुहते गुणान्। गुणैर्गुणान् सभुञ्जान आत्मः प्रद्योतितैः प्रभो मन्यमान इदं सृष्टमात्मा मानमिह सज्जते। मात्मानामिह सज्जते कर्माणि कर्मभिः कुर्वन् सनिमित्तानि देहभृत् ततत् कर्मफलं गृह्णन् भ्रमतिह सुखेतरम्। इत्थं कर्मगतिर्गच्छन् बौहभद्रवः पुमान् आभूत संप्लवात् सर्ग प्रलयावश्नुते वसः। धातुपप्लवासन्ने व्यक्तं द्रव्यगुणात्मकम् अनादिनिधनः कालो यव्यक्ता अपकर्षति। शतवर्षायना वृष्टिर्भविष्यत्युल्बणा भुवि तत्कालोपचितो स्नार्को लोकास्त्रीन् प्रतयिष्यति। पाताललतमारभ्य संकर्षणमुखानलः दहनूर्ध्वशिखो विश्ववर्धते वायुनिरितः। साम्वर्तको मेघगणो वर्षति स्म शतं समः धारावीयस्तभिर्यस्ता विलीयते सलिले विराड। ततो विराजमुत्सृज्य वैराजः पुरुषो नृप अव्यक्तं विशते सूक्ष्मं निरिन्धन इवानलः। वायुना हृतगन्धावुः सलिलत्वाय कल्पते सलिलं तद्धृतरसं ज्योतिष्ठायोपकल्पते। हतरूपं तु तमसा वायो ज्योतिः प्रलीयते हतस्पर्शो काशेन वायुर्नभसि लीयते। कालात्मना हृतगुणं नवसी नभ आत्मनि लीयते। इन्द्रियाणि मनोबुद्धिः सह वैकारिकैर्नृपः प्रविशन्ति ययङ्कारं सगुणैरहमात्मनिः। ईशां माया भगवतः सर्गस्थित्यन्तकारिणी नेत्रिवर्णा वर्णितस्माभिः किं भूयः श्रोतुमिच्छसि। राजोवाच यथैतामैश्वरीं मायां दुस्तरामकृतात्मभिः तरञ्जन्यः स्थूलधियो महर्ष इदमच्युतां मोच्यतां। प्रबुद्ध उवाच कर्मण्यभारमाणानां दुःखहत्यै सुखाय च पश्येत् पाकविपर्यासं मिथुनीचारिणां नृणाम्। नित्यार्जितेन वित्तेन दुर्लभेनात्ममृत्युना गृहापत्याप्तपशुभिः का प्रीतिः साधितैश्चलैः। एवं लोकं परं विद्वान् नश्वरं कर्म निर्मितं सतुल्यासीतयध्वंसं यथा मण्डलवर्तिनां। तस्मात् गुरुं प्रपद्येत जिज्ञासुः श्रेय उत्तमं शाब्दे परिचर्षणातं ब्रह्मण्योपशमाश्रयम्। तत्र भागवतान् धर्मान् शिक्षेद गुरुवात्मदैवतः अमाययानुवृत्त्या यै तुष्यतीदात्मनो हरिः। सर्वतो मनसो संग मादौ संगम च साधुषु दया मैत्री प्रश्रयं च भूति सद्वा यथोचितं। शौचं तपस्थितिक्षां च मौनं स्वाध्यायमार्जवं ब्रह्मचर्यम् अहिंसां च समत्वं द्वन्द्वसंगयोः। सर्वत्रामीश्वरान्मीक्षां कैवल्यमनिकेतनां विविक्तः चिरवसनं सन्तोषं येन केनचित्। श्रद्धां भागवती शास्त्री निन्दां मन्यत्र चापिः मनोवाक्कर्मदण्डं च सत्यं समदमावपि। श्रवणं कीर्तनं ध्यानं हरेरद्भुतकर्मणः जन्मकर्मगुणानां च तदर्थेऽखिलचेष्टितम्। इष्टं दत्तं जपो तपो जप्तं व्रतं यच्चात्मनः प्रियं दारान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम्। एवं कृष्णमनाथेषु मनुष्येषु च सौहृदं परिचर्यां चोभ यत्र महत्सु नृषु साधुषु। परस्परानुकथनं पावनं भगवद्यशः मीतो रथिर्मिथ तुष्टिर्निवृत्तिर्मिथ आत्मनः।
स्मरन्तः स्मारयन्तः मिथो योगहरं हरिं भक्त्या सञ्जातया भक्त्या बिभ्रत्यो पुलकां तनुं क्वचित् रुदन्त्याच्युतचिन्तया क्वचित् हसन्ति नन्दन्ति वदन्त्यलौकिकाः नृत्यन्ति गायन्त्यनुशीलयन्त्यजं भवन्ति तूष्णीं परमेत्यनिर्वृतः इति भागवतान् धर्मान् शिक्षन् भक्त्या तदुत्थया नारायण परो मायां मञ्जस्तरदुस्तरां राज उवाच नारायण विधानस्य ब्राह्मणः परमात्मनः निष्ठामर्हतनो वक्तुं इयं हि ब्रह्मवित्तमः पिप्पलायन उवाच स्थितुद्भव प्रलयहेतुहेतुरस्य यत् स्वप्नागर सुषुप्तिषु सद्बहिश्च देहीन्द्रिया सुहृदयानि चरन्ति येन सञ्जीवितानि तदवेहि परं नरेन्द्र नैतन्मनो विशति वागुतचक्षुरात्मा प्राणेन्द्रियाणि च यथार्नलमर्चिषस्वः शब्दो विबोधकनिषेधतयात्ममूलम् अर्थोक्तमाह यदृशेन निषेधसिद्धिः स्वत्तं रजस्तमैति त्रिविवेकमादौ सूत्रं महानहमिति प्रवन्ति जीवं ज्ञानक्रियार्थफलरूप तयोरुशक्ति ब्रह्मैव भाति सतसत्तयो परं यत् नात्मा जजान्न मरिष्यति नैधतोऽसौ न क्षीयते सवन विदिव्यविचारिणां हि सर्वत्र स्वसदनपायुपलब्धिमात्रं प्राणो यथेन्द्रियबलेन विकल्पितं सद् अण्डेषु पेशिषु तरस्व विनिश्चितेषु प्राणो हि जीवमुपधावति तत्र तत्र सन्ने यदिन्द्रियगणे हमी च प्रसुप्ते कूटस्थ आशय मृते तदनु स्मृतिर्नः यर्यब्जनावचरणैर्षणयोरुभक्त्या चेतो मलानि विधमेत गुणकर्मजानि तस्मिन् विशुद्ध उपलभ्य त आत्मतत्त्वं साक्षात् यथा मलदृशोः सवितृप्रकाशः राज उवाच कर्मयोगं पततनः पुरुषो येन संस्कृत विदूये हासु कर्माणि नैष्कर्म्यं विन्द्यते परम् एवं प्रश्न ऋषिं पूर्वं मपृच्छं पितुरन्तिके नाब्रुवन् ब्राह्मणः पुत्रा तत्र कारणमच्युताम् आबृहोत्र उवाच कर्मा कर्म विकर्मेति वेदवादो न लौकिकः वेदस्य चुषरात्मत्वाद् तत्र मुह्यन्ति सूरयः परोक्षवादो वेदोऽयं बालानां मनुशासनं कर्ममोक्षाय कर्माणि विद्यते यगदं यथा नाचरति यस्तु वेदोक्तं स्वयमज्ञो जितेन्द्रियः विकर्मणा यधर्मेण मृत्योर्मृत्युमुपैति सः वेदोक्तमेव कुर्वाणो निसङ्गोऽर्पितमीश्वरे नैष्कर्म्यां लभते सिद्धिं रोचनार्था फलश्रुतिः य आसुहृदय ग्रन्थिं निजे हिर्षु परात्मनः विधिनोपचरित देवं तन्त्रोक्तेन च केशवं लब्धानुग्रह आचार्याद् तेन सन्दर्शितागमः महापुरुषमभ्यर्चेन् मृत्वा भीमतयात्मनः शुचिः सम्मुखमासीनः प्राणः सम्मनादिभिः पिण्डं विशोध्य सन्न्यास कृतरक्षोर्चयेद् हरिम् अर्चादौ हृदये चापि यथा लब्धोपचारकैः द्रव्यच्छित्यात्मलिङ्गानि निष्पाद्य प्रोक्षचासनं वाद्यदीनोपकल्प्याथ सन्निधाप्य समाहितः हृदादिभिः कृतन्यासो मूलमन्त्रेण चार्चयेद् साङ्गोपाङ्गां सपार्षदां तां मूर्तिं स्वमन्त्रतः पादार्घ्यर्च मणियाद्यैः स्नानवासो विभूषणैः गन्धमाल्यक्षतस्रग्भिर्धूपः दीपोपहारकैः साङ्गं सम्पूज्य विधिवत् स्तवैः स्तुत्वा नमेद हरिम् आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजयेद् हरिः श्रीसमाधाय शिरसि स्वधाम्न्यो दास्य सत्कृतम् एवं मन्यहर्क तो यादावतिथो हृदये च यः यजतिं ईश्वरमात्मानम् अचिराच्युच्यते मुच्यते हि सः यजति ईश्वरमात्मानं मचिरां मुच्यते हि सः
जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे तृतीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।